अपराधक्षमापनस्तोत्रम् अपराधशतम् कृत्वा जगदम्बेति चोच्चरेत् याम् गतिम् तमवाप्नोति न ताम् ब्रह्मादयः सुराः सापराधोऽस्मि शरणम् इदानीमनुकम्प्यो है यथेच्छसि तथा कुरु अज्ञानाद्विस्मृतेर्भ्रान्त्यायन्यूनमधिकम् कृतम् तत्सर्वम् क्षम्यताम् देवि प्रसीदपरमेश्वरि कामेश्वरि जगन्मातः सच्चिदानन्दविग्रहेम् गृहाणार्चामि माम् प्रीत्या प्रसीद परमेश्वरि सर्वरूपमयी देवी सर्वम् देवीमयम् जगत् अतोऽहं विश्वरूपान् त्वान्नमामि परमेश्वरीम् यदक्षरम् पदभ्रष्टम् मात्राहीनञ्च यद्भवेत् पूर्णम् भवतु तत्सर्वम् त्वत्प्रसादान्महेश्वरि यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीरितम् तदस्तु सम्पूर्णतमम् प्रसादतः सङ्कल्पसिद्धिश्च सदैव जायताम् यन्मात्रा बिन्दुबिन्दुद्वितयपदपदद्वन्द्वर्णादिहीनम् भक्त्या भक्त्यानुपूर्वम् प्रसभकृतिवशात् व्यक्तमव्यक्तमम्ब मोहादज्ञानतोवापठितमपठितम् साम्प्रतन्ते स्तवेस्मिन् तत्सर्वम् साङ्गमास्ताम् भगवति वरदे त्वत्प्रसादात्प्रसीद प्रसीद भगवत्यम्ब प्रसीदभक्तवत्सले प्रसादं कुरु मे देवि दुर्गे देवि नमोऽस्तु ते प्रसीद प्रसीदभक्तवत्सले प्रसादं कुरु मे देवि दुर्गे देवि नमोऽस्तु ते प्रसीद भगवत्यम्ब प्रसीदभक्तवत्सले प्रसादं कुरु मे देवि दुर्गे देवि नमोऽस्तु ते इति अपराधक्षमापणस्तोत्रम् सम्पूर्णम्